कुरुक्षेत्रे समावेतायुयोत्सवः मामक्कपाण्डवासैव इमपूर्वतसज्ञयः जायसी चेतमनस्ते मता वृत्तिर्जनार्दन तर्किं कर्मणि गौरेण नियोजयसि केशवः रामिष्ठेनेव वाक्येन बुद्धिं मोहयसि वने तदेकं वद नित्यत्या येन श्रेयोऽहमाप्नुयात् लोकेऽस्मिन् विदिताविश्य पुरा प्रोक्ता मया नघः एवं परंपरा प्राप्ता इमां राजर्षयो विदुः न कालेनेह महता योगो नष्टः परन्तपः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणपानसमायुक्तः व्रजामि अन्यं चतुर्विधम् अनन्तविजयं राजा कुन्तीपुत्रो हरिहरः रघुलसहदेवस्य सुभाषमणिपुष्पकौ अथ चैन्यं नित्यजातं नित्यं वावन्यसे मृतं तथा वित्वं महाभावो नैवं शोधितुमर्हसि. Please give a big round of applause. నిజం చెప్తున్నానండి, ఈ వయసులో నాకు టింకల్ టింకల్ అయితే చదవ ఏమి రాదు. పైన చెప్పేస్తున్నారు స్వామి, భలే కాంపిటీషన్ ఎక్కువ అయిపోతుంది. Please give once again a big round of applause for before seeing the next performance to Yogesh. Thank you, Yogesh. వెళ్దామా?